श्रीराधाकृष्णाभ्यां नमः। वन्दे गोविन्ददेवस्य नाम नारायणं सदा। अबुद्ध्यापि यदुच्चार्य मुक्तः पापोऽप्यजामिलः। ॐ नमो भगवते वासुदेवाय। अथ षष्ठस्कन्धः। अथ प्रथमोऽध्यायः। राजोवाच, निवृत्तिमार्गः कथित आदौ भगवता यथा क्रमयोगोपलब्धेन ब्रह्मणा यदसंश्रितिः। प्रवृत्तिलक्षणश्चैव त्रैगुण्यविषयो मुने योऽसावलीनप्रकृतेर्गुणसर्गः पुनः पुनः। अधर्मलक्षणा नाना नरकाश्चानुवर्णिताः। मन्वन्तरश्च व्याख्यातो आद्यः स्वायम्भुवो यतः। प्रियव्रतोत्थानपदोर्वंशस्तच्चरितानि च द्वीपवर्षसमुद्राद्रि नद्युद्यानवनस्पतीन् धरामण्डलसंस्थानम् भागलक्षणमानतः ज्योतिषां विवराणां च यथेदमसृजद्विभुः। अधुनेह महाभाग यथैव नरकान्नरः नानोग्रयातनान्नेया तन्मे व्याख्यातुमर्हसि। श्रीशुक उवाच, न चेदिहैवापचितिं यथांहसः कृतस्य कुर्यान्मन उक्तिपाणिभिः। ध्रुवं स वै प्रेत्य नरकानुपैति ये कीर्तिता मे भवतस्तिग्मयातनाः। तस्मात्पुरैवाश्विह पापनिष्कृतौ यतेतमृत्योरभिपद्यतात्मना। दोषस्य दृष्ट्वा गुरुलाघवं यथा भिषक्चिकित्सेत रुजां निदानवित्। राजोवाच, दृष्टश्रुताभ्यां यत्पापं जानन्नप्यात्मनो हितं करोति भूयो विवशः प्रायश्चित्तमथो कथम्। क्वचिन्निवर्तते भद्रा क्वचिच्चरति तत्पुनः प्रायश्चित्तमतोपार्थम् मन्ये कुञ्जरशौचवत्। श्रीशुक उवाच, कर्मणा कर्मनिर्हारो न ह्यात्यन्तिकैष्यते अविद्वदधिकारित्वात् प्रायश्चित्तं विमर्शनम्। नाश्नतः पथ्यमेवान्न व्याधयोऽभिभवन्ति हि एवं नियमकृतराजन् शनैः क्षेमाय कल्पते। तपसा ब्रह्मचर्येण शमेन च दमेन च त्यागेन सत्यशौचाभ्याम् यमेन नियमेन च देहवाग्बुद्धिजं धीरा धर्मज्ञाः श्रद्धयान्विताः क्षिपन्त्यघं महदपि वेणुगुल्ममिवानलः।
केचित् केवलया भक्त्या वासुदेव परायणाः अघं धुन्वन्ति कार्ष्ण्येन निहारमिव भास्करः न तथा इह गवान् राजन् पूयेतोतप आदिभिः यथा कृष्णार्पित प्राण स्तत्पूरुष निषेवया सद्रीचीनो ह्ययम् लोके पन्थाः क्षेमो कुतो भयः सुशीलाः साधवो यत्र नारायण परायणाः प्रायश्चित्तानि चीर्णानि नारायण पराङ्मुखम् नानिष्पुनन्ति राजेन्द्र सुराकुम्भमिवापगाः सकृन्मनः कृष्णपदारविन्दयोर् निवेशितं तद्गुणरागियैरिह न तेयमं पाशभृतश्च तद्भटान् स्वप्नेऽपि पश्यन्ति हि चीर्णनिष्कृताः अथ चोदाहरन्तीम मितिहासं पुरातनम् दूतानां विष्णुयमयोः संवादस्तं निबोध मे कान्यकुब्जे द्विजः कश्चित् दासीपतिरजामिलः नाम्ना नष्ट सदाचारो दास्याः संसर्गदूषितः बन्ध्यक्षकैतवैश्चौर्यैर्गर्हितां वृत्तिमास्थितः बिभ्रत्कुटुम्बमशुचिर्यातयामास देहिनः एवं निवसतस्तस्य लालयानस्य तत्सुतान् कालोत्यगान् महान् राजन् अष्टाशीत्यायुषः समाः तस्य प्रवयसः पुत्रा दश तेषां तु योऽवमः बालो नारायणो नाम्ना पित्रोश्च दयितो भृशम् सौबद्धहृदयस्तस्मिन्नर्भके कलभाषिणि निरीक्षमाणस्तल्लीलां मुमुदे जरठो भृशम् भुञ्जानः प्रपिबन् खादन् बालकस्नेहयन्त्रितः भोजयन् पाययन् मूढो नो वेदागतमन्तकम् स एवं वर्तमानोऽज्ञो मृत्युकाल उपस्थिते मतिं चकारतनये बाले नारायणाह्वये सोपाशहस्तान् स्त्रीन् दृष्ट्वा पुरुषान् भृषदारुणान् वक्रतुण्डानूर्ध्वरोम्ण आत्मानं नेतुमागतान् दूरे क्रीडनकासक्तो पुत्रं नारायणाह्वयं प्लावितेन स्वरेणोच्चै राजुहावाकुलेन्द्रियः निशम्य म्रियमाणस्य ब्रुवतो हरिकीर्तनम् भर्तुर्नाम महाराज पार्षदाः सहसापतन् विकर्षतोऽन्तर्हृदयात् दासीपतिमजामिलम् यमप्रेष्यान् विष्णुदूता वारयामासुरोजसा
ऊचुर्निषेधितास्तांस्ते वैवस्वतपुरःसराः केयूयं प्रतिषेद्धारो धर्मराजस्य शासनम्। कस्य वा कुत आयाताः कस्मादस्य निषेधथ किं देवा उपदेवा वा यूयं किं सिद्धसत्तमाः। सर्वे पद्मपलाशाक्षाः पीतकौशेयवाससः किरीटिनः कुण्डलिनो लसत्पुष्करमालिनः। सर्वे च नूतनवयसः सर्वे चारुचतुर्भुजाः धनुर्निषङ्गासि गदा शङ्खचक्राम्बुजश्रियः। दिशोभितिमिरालोकाः कुर्वन्तः स्वेन रोचिषा किमर्थं धर्मपालस्य किङ्करान्नो निषेधथ। श्रीशुक उवाच इत्युक्ते यमदूतैस्तैर्वासुदेवोक्तकारिणः तान् प्रत्यूचुः प्रहस्येदम् मेघनिर्नादया गिरा। विष्णुदूता ऊचुः यूयं वै धर्मराजस्य यदि निर्देशकारिणः ब्रूतधर्मस्य नस्तत्त्वं यच्च धर्मस्य लक्षणम्। कथं स्विध्रियते दण्डः किं वास्य स्थानमीप्सितम् दण्ड्याः किं कारिणः सर्वे आहोऽस्वित् कतिचिन्निर्णाम्। यमदूता ऊचुः वेदप्रणिहितो धर्मो यधर्मस्तद्विपर्ययः वेदो नारायणः साक्षात् स्वयम्भूरिति शुश्रुम। येन स्वधाम्न्यमीभावा रजः सत्त्वतमोमयाः गुणानामक्रियारूपैर्विभाव्यन्ते यथा तथम्। सूर्योऽग्निः खं मरुद्गावः सोमः सन्ध्याहनी दिशः कं कुः कालो धर्म इति येते दह्यस्य साक्षिणः। एतैरधर्मो विज्ञातः स्थानं दण्डस्य युज्यते सर्वे कर्मानुरोधेन दण्डमर्हन्ति कारिणः। सम्भवन्ति हि भद्राणि विपरीतानि च नघाः कारिणां गुणसङ्गोऽस्ति देहवान्नह्य कर्मकृत्। येन यावान्यथा धर्मो धर्मो वेह समीहितः स एव तत्फलं भुङ्क्ते तथा तावदमुत्र वै। यथेह देवप्रवरास्त्रैविध्यमुपलभ्यते भूतेषु गुणवैचित्र्यात्तथान्यत्रानुमीयते। वर्तमानोऽन्ययोः कालो गुणाभिव्यापको यथा एवं जन्मान्ययोरेतद्धर्माधर्मनिदर्शनम्। मनसैव पुरे देवः पूर्वरूपं विपश्यते अनुमीमांसते पूर्वं मनसा भगवानजः। यथाज्ञस्तमसा युक्त उपास्ते व्यक्तमेव हि न वेदपूर्वमपरम् नष्टजन्मस्मृतिस्तथा।
पञ्चभिः कुरुते स्वार्थान् पञ्चवेदाथ पञ्चभिः एकस्तु षोडशेन त्रीन् स्वयं सप्तदशोऽश्नुते तदेतत् षोडशकलौ लिङ्गं शक्तित्रयं महत् दत्तेऽनुसंश्रितिं पुंसि हर्षशोकभयार्तिदा देह्यज्ञोजितषड्वर्गो नेच्छन् कर्माणि कार्यते कोशकार इवात्मानं कर्मणाच्छाद्य मुह्यति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म गुणैः स्वाभाविकैर्बलात् लब्ध्वा निमित्तमव्यक्तौ व्यक्ताव्यक्तं भवत्युत यथा योनि यथा बीजं स्वभावेन बलीयसा एष प्रकृतिसंगेन पुरुषस्याभिपर्ययः आसीत् स एव न चिराद् ईशसङ्गाद् विलीयते अयं हि श्रुतसम्पन्नः शीलवृत्तगुणालयः धृतव्रतो मृदुर्दान्तः सत्यवान् मन्त्रविच्छुचिः गुर्वग्न्यतिथिवृद्धानां शुश्रूषुर्निरहङ्कृतः सर्वभूतसुहृत्साधुर्मितवागनसूयकः एकदासौ वनं यातः पितृसन्देशकृद्विजः आदाय तथावृत्तः फलपुष्पसमित्कुशान् ददर्शकामिनं कञ्चित् शूद्रं सह भुजिष्यया पीत्वा च मधुमैरेयं मदाघूर्णितनेत्रया मत्तया विश्लथ नीव्या व्यपेतं निरपत्रपं क्रीडन्तमनुगायन्तं हसन्तमनयान्तिके दृष्ट्वा तां कामलिप्तेन बाहुना परिरम्भिताम् जगामहृच्छयवशं सहसैव विमोहितः स्तम्भयन्नात्मनात्मानं यावत् सत्त्वं यथा श्रुतं नाशशाकसमाधातुं मनो मदनवेपितम् तन्निमित्तस्मरव्याज ग्रहग्रस्तो विचेतनः तामेव मनसा ध्यायन् स्वधर्माद्विररामः तामेव तोषयामास पितॄणार्थेन यावता ग्राम्यैर्मनोरमैः कामैः प्रसीदेत यथा तथा विप्रां स्वभार्यामप्रौढां कुले महति लम्भितां विससर्जाचिरात् पापः स्वैरिण्यापाङ्गविद्धधीः यतस्ततश्चोपनिन्ये न्यायतोऽन्यायतो धनं बभारास्याः कुटुम्बिन्याः कुटुम्बं मन्दधीरयम् यदसौ शास्त्रमुल्लङ्घ्य स्वैरचार्यार्यगर्हितः अवर्तत चिरं काल मघायुरशुचिर्मलात् तत एनं दण्डपाणेः सकाशं कृतकिल्विषम् नेष्यामो कृतनिर्वेशं
यत्र दण्डेन शुध्यति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिलोपाख्याने प्रथमोऽध्यायः।